केन्द्रीय संस्कृत विश्वविद्यालयस्य मुक्तस्वाध्यायपीठस्य शृङ्गेरी स्वाध्याय केन्द्रस्य प्रस्तुतिः स्वाध्यायपाठः ध्वनिपाठः। स्वागतं व्याहरामि। विषयः साहित्यदर्पणस्य प्रथमः परिच्छेदः, षष्ठः ध्वनिपाठः। तर्हि वयं मम्मटस्य काव्यलक्षणं ज्ञातवन्तः। मम्मटस्य काव्यलक्षणस्य खण्डनम् अपि विश्वनाथः आरब्धवान् अस्ति। तत्र अदोषौ इति दलं न योजनीयं। किमर्थम् इत्युक्ते ञक्कारो ह्ययमेव मे यदरयः इत्यस्मिन् पद्ये दोषः अस्ति, परन्तु तत् पद्यम् उत्तमकाव्यम् इति सर्वेपि आलङ्कारिकाः अङ्गीकुर्वन्ति। अतः यदि अदोषौ शब्दार्थौ काव्यम् इत्युच्यते चेत् अव्याप्तिः दोषः भवति इत्युक्तं। तर्हि ञक्कारो ह्ययमेव इत्यत्र ञक्कारो ह्ययम् इत्यत्र एव दोषः विद्यते। तदनन्तरं विद्यमाने सम्पूर्णे पद्ये तावत् दोषः नास्ति इति चिन्तयामः चेत् तदपि न सम्भवति। एकत्र स्थितः दोषः सर्वस्य अपि पद्यस्य रसम् अपकर्षति, रसाघातं जनयति इति विश्वनाथेन उक्तं। तद्विषये ध्वनिकारस्य आनन्दवर्धनस्य काचित् कारिका अस्ति। तां कारिकां वयं न पठितवन्तः। इदानीं सा कारिका पठनीया। दोषाणां काचित् व्यवस्था अस्ति। नित्यदोषः, अनित्यदोषः इति। साहित्यदर्पणस्य मूलग्रन्थे अपि एतद् भवन्तः द्रष्टुं शक्नुवन्ति। नित्यदोषाः के भवन्ति? अविमृष्टविधेयांशत्वदोषः, च्युतसंस्कृतित्वदोषः इत्यादयः नित्यदोषाः। यत्र कुत्रापि यस्मिन्नपि काव्ये यदि ते दृश्यन्ते तर्हि दोषाः एव। अन्ये केचन दोषाः भवन्ति। उदाहरणार्थं श्रुतिदुष्टादयः दोषाः, ते दोषाः अनित्याः भवन्ति। किमर्थं? श्रुतिदुष्टः दोषः कः इत्यस्माभिः ज्ञातव्यम्। येषां शब्दानां श्रवणेन कर्णे क्लेशः भवति। इत्युक्ते तत्र रेफः अस्ति, महाप्राणः इत्युक्ते ख ध फ इत्यादयः वर्णाः सन्ति, मूर्धन्यषकारः अस्ति, संयुक्ताक्षराणि बहूनि सन्ति। तादृशस्थले रमणीयता तथा न भवति। उदाहरणं दत्तं वर्तते श्रुतिदुष्टदोषस्य। कार्तार्थ्यं यातु तन्वङ्गी कदानङ्गवशं वदा इति। इयम् अनङ्गवशं वदा तन्वङ्गी। तन्वङ्गी इत्युक्ते सुन्दरी, अनङ्गवशं वदा इत्युक्ते मन्मथाविष्टा, कामाविष्टा सुन्दरी। कदा कार्तार्थ्यं याति? कार्तार्थ्यम् इत्युक्ते धन्यतां कदा याति? तस्याः विवाहः कदा भवति? पतिः कदा प्राप्यते इत्यर्थे इदं प्रयुक्तं। परन्तु पदम् अस्ति तत्र कार्तार्थ्यम् इति। शृङ्गाररसाभिव्यञ्जकम् इदं पद्यं कार्तार्थ्यम् इति श्रवणेन तत्र रसस्य आस्वादने बाधः भवति। अपरः कश्चन श्लोकः अस्ति वेणीसंहारनाटके। चञ्चद्धुजभ्रमितचण्डगदाभिघातसञ्चूर्णितोरुयुगलस्य सुयोधनस्य स्त्यानावनद्धघनशोणितशोणपाणिः उत्तंसयिष्यति कचांस्तव देवि भीमः इति। अत्रापि सा एव स्थितिः। परुषवर्णाः एव सन्ति। कथं? चञ्चद्धुजभ्रमित फकारः रेफः, चण्डा डकारः गदाभिघात। सर्वत्रापि परुषवर्णाः महाप्राण अक्षराणि एव सन्ति। तथापि अत्र रसः सम्यक्तया आस्वाद्यते। किमर्थम्? अत्र वीरः रसः न तु शृङ्गारः।
वीररसे एतादृशाः एव वर्णाः आवश्यकाः। रङ्गमञ्चे क्रुद्धः कश्चन नटः चञ्चद्भुजः इत्यत्र मञ्जीरशब्दान् प्रयुङ्क्ते चेत् इत्युक्ते मृदुपदानि प्रयुङ्क्ते चेत् तस्य रोषः अस्ति इत्यपि न ज्ञायते। भीमः चञ्चद्भुजभ्रमितचण्डगदाभिघात इत्यत्र मम गदया तव ऊरुं ताडयामि इति वदति चेत् ललितवर्णैः सुयोधनस्य भीतिः एव न भवति। तत्र वीररसे परुषवर्णाः महाप्राणवर्णाः संयुक्तवर्णाः अपेक्षिताः। श्रुतिदुष्टत्वं दोषः न भवति, परन्तु शृङ्गारे दोषः भवति। एवं श्रुतिदुष्टदोषस्य विषयः। परन्तु अविमृष्टविधेयांशदोषः च्युतसंस्कृतित्वं दोषः। च्युतसंस्कृतित्वम् इत्युक्ते यत्र व्याकरणदोषः भवति काव्ये तत्र च्युतसंस्कृतित्वं दोषः भवति। च्युतसंस्कृतिदोषः शृङ्गारेऽपि न भवेत्, वीरेऽपि न भवेत्। एवमेव इदानीम् अस्माभिः पठितः अविमृष्टविधेयांशदोषः अथवा विधेयाविमर्शदोषः। विधेयाविमर्शदोषः शृङ्गाररसेऽपि न भवेत्, वीररसेऽपि न भवेत्, करुणरसेऽपि न भवेत्। अत एव उक्तं यदि अत्र अविमृष्टविधेयांशत्वदोषः नास्ति इति भवद्भिः उच्यते तर्हि दोषाणां नित्यानित्यव्यवस्था अपि न स्यात् इति। तदुक्तं ध्वनिकृता। तर्हि ध्वन्यालोककारेण एतस्मिन् विषये किमुक्तम् इति अस्माभिः ज्ञातव्यम् अस्ति। श्रुतिदुष्टादयो दोषाः अनित्या ये च दर्शिताः ध्वन्यात्मन्येव शृङ्गारे ते हेया इत्युदाहृताः इति। श्रुतिदुष्टादयः दोषाः ये अनित्याः दर्शिताः ते ध्वन्यात्मनि शृङ्गारे एव हेयाः इत्यन्वयः। ध्वन्यात्मनि शृङ्गारे इत्युक्ते यत्र शृङ्गाररसः प्रधानतया भवति तत्र एव श्रुतिदुष्टादयः दोषाः हेयाः, न तु वीररसादौ इत्यर्थः। ध्वनिकृता ध्वन्यालोककारेण आनन्दवर्धनेन अपि अनुमतः। केवलम् अहं विश्वनाथः न वदामि, आनन्दवर्धनः अपि वदति इति। तर्हि अस्माभिः सरलतया एतावदवगन्तव्यम् अस्ति। विधेयाविमर्शदोषः नित्यदोषः। शृङ्गारे भवति चेदपि दोषः अस्ति, वीरे भवति चेदपि दोषः अस्ति। अतः न्यक्कारो ह्ययमेव इत्यत्र विद्यमानः दोषः अनित्यः इति वक्तुं न शक्यते। सः नित्यदोषः भवति। दोषः तु अस्ति इति अस्माभिः पूर्वमेव दर्शितं। पुनः मम्मटस्य काव्यलक्षणे गन्तव्यं। किमुक्तम्? अदोषौ शब्दार्थौ काव्यं। तर्हि न्यक्कारो ह्ययमेव इत्यत्र तु दोषः अस्ति। अदोषौ इति लक्षणं न सङ्गच्छते। अतः पुनः अव्याप्तिः लक्षणदोषः इति। तर्हि भवताम् इदानीं प्रश्नः स्यात्, दोषयुक्तं सर्वमपि काव्यं भवति वा इति। एतस्य उत्तरं विश्वनाथः सम्प्रति न वदति, तथापि भवताम् अवगमनार्थम् अहं वदामि। काव्ये दोषाः भवितुम् अर्हन्ति, परन्तु रसः मुख्यः स्यात्। यत्र आस्वाद्यत्वं वर्तते तत्र दोषः अपि भवितुम् अर्हति। उदाहरणार्थं वयं पाकरसम् आस्वादयामः, रोटिकां खादामः। रोटिकाखादनावसरे अथवा रोटिकानिर्माणावसरे रोटिकायां लवणं किञ्चित्, रोटिकायाम् इत्युक्ते रोटिकापिष्टे लवणं किञ्चित् स्थापनीयम्। पाचकः लवणं संस्थाप्य रोटिकापिष्टं निर्मातुं विस्मरति। इदानीं रोटिकापिष्टे लवणं नास्ति, तर्हि तद् दोषयुक्तं रोटिकापिष्टं सञ्जातं। परन्तु पाचकः एवमपि कर्तुं शक्नोति। केचन पाचकाः एवमपि कुर्वन्ति। यदि पिष्टे लवणस्थापनं विस्मर्यते तर्हि व्यञ्जनं यद् भवति, व्यञ्जनम् इत्युक्ते
सागु पल्य इत्यादिकम् उच्यते। व्यञ्जनं यद्भवति तत्र किञ्चित् अधिकं लवणं स्थापयन्ति। तदानीं यः खादति सः व्यत्यासं नावगच्छति, पिष्टे लवणमस्ति वा नास्ति वा। तद् कर्तुमपि महत् कौशलम् आवश्यकम्। अस्मादृशाः एवं कुर्वन्ति चेत् व्यञ्जने लवणम् अधिकम् अस्ति इति झटिति वदन्ति। कौशलवान् पाचकः तथा कर्तुं शक्नोति। एवमेव कवेः पद्ये किञ्चन दोषः विद्यते, परन्तु रसास्वादनकाले सः दोषः न ज्ञायते चेत्, दोषः विद्यते चेदपि चिन्ता नास्ति, तद् काव्यं भवितुम् अर्हति इति विश्वनाथस्य मतम्। अत एव अग्रे उक्तं न हि कीटानुवेधादयो रत्नस्य रत्नत्वं व्याहन्तु मीशाः अपि तु उपादेय तारतम्यमेव कर्तुम् इति। मूलग्रन्थे एषा पङ्क्तिः अस्ति। किञ्चिदिव अन्वेषणं कुर्वन्तु। लब्धा वा मूलापङ्क्तिः? न हि कीटानुवेधादयो रत्नस्य रत्नत्वं व्याहन्तु मीशाः अपि तु उपादानतारतम्यमेव कर्तुम् इति। अत्रापि काचित् लघुकथा वक्तव्या। कथा नास्ति, प्रसङ्गः वक्तव्यः। कश्चन रत्नस्य किं लक्षणम् इति पृच्छति। सः रत्नं न जानाति। एवं पृष्टे महामूल्यतैजसत्वं रत्नत्वम् इति वक्तव्यम्। महामूल्यतैजसत्वम् इत्युक्ते मूल्यं, रत्नस्य बहु मूल्यं भवति। यथा शिलाखण्डाः न्यूनमूल्येन लभ्यन्ते तथा रत्नं न्यूनमूल्येन न लभ्यते। अनन्तरं तैजसत्वम् अपि भवति, अत एव तस्य मूल्यं। तैजसत्वम् इत्युक्ते कान्तिः, छविः, शोभा इत्युच्यते। शोभा अपि रत्नस्य भवति। एवं यस्य शोभा भवति, यस्य मूल्यं च भवति, तद् रत्नम् इति वक्तव्यम्। मम्मटस्य समीपे गत्वा रत्नस्य लक्षणम् इति किम् इति पृच्छति चेत् सः किं वदेत् इति विश्वनाथः तम् उपहसति। सः किं वदेत्? कीटानुवेधादिरहितत्वम् इति। तर्हि रत्नं कुत्र लभ्यते? रत्नं समुद्रे लभ्यते। समुद्रे रत्नं केवलं न भवति, अनेके जन्तवः भवन्ति, मीनादयः, लघु लघु कीटाः अपि भवन्ति। ते कीटाः रत्नस्य दंशनं कुर्वन्ति। रत्नस्य दंशनेन तस्मिन् रत्ने किञ्चन रन्ध्रं भवति। तद् रत्नं कश्चन आनयति। तस्यापि रत्नस्य मूल्यम् अस्ति, तस्यापि रत्नस्य कान्तिः अस्ति। तर्हि इदानीं किं ज्ञातमस्माभिः? महामूल्यतैजसत्वं रत्नलक्षणम् इति वक्तव्यं, न तु कीटानुवेधादिरहितत्वम् इति। इदानीं पुनः काव्यलक्षणे आगच्छामः। काव्यलक्षणं किम् उक्तं? दोषरहितौ शब्दार्थौ काव्यम् इति। परन्तु दोषसहितम् अपि काव्यं भवति इति विश्वनाथेन दर्शितम्। एवं दोषरहितं काव्यम् इति कथनं कीटानुवेधरहितं रत्नम् इति कथनस्य सदृशम्, तथा न वक्तव्यम् इति विश्वनाथः वदति। अग्रेपि मूलग्रन्थे काचित् पङ्क्तिः अस्ति, पश्यन्तु। न हि कीटानुवेधादयो रत्नस्य रत्नत्वं व्याहन्तु मीशाः किन्तु उपादेय तारतम्यमेव कर्तुम्। उपादेयम् इत्युक्ते ग्रहणम्। इदं रत्नं ग्राह्यं वा इति पृच्छति चेत् किं वदन्ति? ग्रहीतुं शक्यते। इदम् इत्युक्ते यस्मिन् कीटेन रत्ने कीटेन कृतः रन्ध्रः अस्ति, तादृशं रत्नम् अहं स्वीकरोमि वा इति पृच्छति चेत् विवेकी किं वदति? स्वीकरोतु, चिन्ता नास्ति, परन्तु मूल्यं किञ्चित् न्यूनं ददातु। 10,000 रूप्यकाणि रत्नस्य मूल्यम् इति वदति चेत् उत्तमरत्नस्य मूल्यं, यस्मिन् कीटानुवेधः नास्ति तस्य रत्नस्य मूल्यं 10,000 इति वदति चेत् भवान् 3,000 दत्वा यस्मिन् रत्ने रन्ध्रः अस्ति तद् रत्नं स्वीकरोतु इति वदति। एवम् उपादेय तारतम्यम् एतं ग्रहीतुं शक्यते, परन्तु न्यूनमूल्येन।
एतस्य मूल्यम् अधिकं वर्तते इति इदम् उत्तमं वर्तते इदम् उत्तमं नास्ति इति उपादेयतारतम्यं कर्तुम् एव कीटानुवेधादयः सन्ति। तद्वत् श्रुतिदुष्टादयः दोषाः काव्यस्य तद्वत् श्रुतिदुष्टादयोऽपि काव्यस्य इति विश्वनाथस्य पङ्क्तिः मूलग्रन्थे। श्रुतिदुष्टादयः दोषाः इदं काव्यं सम्यक् अस्ति इदं काव्यं तथा सम्यक् नास्ति इति वक्तुं कारणीभूताः भवन्ति, न तु एतत् काव्यमेव नास्ति इति वक्तुम्। अत एव अग्रे एकः श्लोकः अपि दत्तः। कीटानुविद्धरत्नादि साधारण्येन काव्यता दुष्टेष्वपि मता यत्र रसाद्यनुगमस्फुटः इति। कीटानुविद्धरत्नादि साधारण्येन काव्यता। कीटानुविद्धरत्ने यथा काव्यता साधारण्येन भवति तद्वत् दुष्टेष्वपि शब्दार्थेषु मता रसाच्चनुगमात् स्फुटः इत्युक्ते स्फुटतया रसप्रतीतिः भवति, रसास्वादः भवति इति कारणतः यत्र दोषः अस्ति तत्रापि काव्यत्वम् अस्ति इति वक्तुं शक्यते इति विश्वनाथः समर्थयति। अदोषौ इत्यत्र किञ्चन भागः अवशिष्टः, तदपि पश्यामः। किञ्च नन्वीषदर्थे नयः प्रयोगः इत्युक्ते एतदपि न वक्तव्यम् इति। तर्हि नै शब्दस्य 6 अर्थाः सन्ति। के ते 6 अर्थाः कारिकां वदामि, अवश्यं चेत् उल्लिखन्तु, पुस्तके लिखन्तु, भवतां पाठ्यसामग्र्यामपि स्यात्। तच्छादृश्यम् अभावश्च तदन्यत्वं तदल्पता अप्राशस्त्यं विरोधश्च नन्यर्था 6 प्रकीर्तिताः इति। एवं 6 अर्थाः सन्ति। अत्र अदोषौ इत्यत्र समासः अस्माभिः कथं कृतः? न विद्यते दोषः ययोः तौ इति। अत्र न इत्यस्य अर्थः विरोधता न विद्यते इत्यस्य अत्र दोषः नास्ति इति न, परन्तु ईषद्दोषौ शब्दार्थौ काव्यम् इति वदामः। ईषत् इत्युक्ते किञ्चित् इत्यर्थः। यत्र शब्दार्थयोः किञ्चित् दोषः भवति, यथा न्यक्कारोहेमे किञ्चिदेव दोषः अस्ति, तच्छब्दार्थौ तादृशशब्दार्थौ काव्यम् इति वदामः इति चेत् एतदपि न सम्भवति। किमर्थम्? ईषद्दोषयोः काव्ये नियतत्वात् इति वदति विश्वनाथः। इत्युक्ते ईषद्दोषौ शब्दार्थौ काव्यम् इत्युक्ते किं सञ्जातं? काव्ये किञ्चित् दोषः, किञ्चित् दोषः, लघुदोषः नियमेन स्यात्। यत्र लघुदोषः अस्ति तदेव काव्यं भवति इति कथनम् इव अभवत्, परन्तु तथा नास्ति। यत्र दोषः नास्ति तदपि काव्यं भवितुमर्हति किल। अतः एवमुक्ते काव्यं प्रविरलविषयं निर्विषयं वा स्यात् इति वदति। अदोषौ इत्युक्ते तर्हि काव्यं प्रविरलविषयं स्यात्। एवमुक्ते इत्युक्ते अदोषौ इत्युक्ते काव्यं प्रविरलविषयं स्यात्। किमर्थं? कुत्रचित् वयं दोषम् अन्वेष्टुं शक्नुमः एव। रत्नस्य आपणं गच्छामः चेत् रत्ने कुत्रचित् वयं दोषम् अन्वेष्टुं शक्नुमः एव, लघुदोषं। तद्वत् काव्यं पश्यामः चेत् सर्वेषु अपि काव्येषु किमपि लघुदोषम् अन्वेष्टुं वयं निश्चयेन शक्नुमः। अतः एवमुक्ते काव्यं प्रविरलविषयं निर्विषयं वा स्यात्। प्रविरलविषयम् इत्युक्ते अतिविरलविषयं स्यात् अथवा निर्विषयं, काव्यमेव नास्ति इति भवेत् इति कृत्वा मम्मटस्य काव्यलक्षणे अदोषौ इति शब्दं विश्वनाथः खण्डयति। तर्हि अदोषौ इति दलस्य खण्डनं कुरुता इत्यपि परीक्षायाम् 8 अङ्कानां प्रश्नः भवितुम् अर्हति। एतत् सर्वं लेखनीयम्। आदौ कथं दोषः, अनन्तरं कस्मिंश्चित् अंशे एव दोषः अस्ति इति पूर्वपक्षः, तदनन्तरं तस्य समाधानम् एवं भवितुं नार्हति। श्रुतिदुष्टादयो दोषाः नित्याय च दर्शिताः इत्यादिकं ध्वनिकारेण अपि उक्तम् इति। तदनन्तरं पुनरपि करणीयं, द्रष्टव्यं ननु ईषदर्थे नयः प्रयोगः इति। नय इत्यस्य ईषदर्थः इति पूर्वपक्षः,
ईषदर्थः भवति चेत् का हानिः इति विश्वनाथस्य उत्तरम्। एवं त्रयः अंशाः प्रश्नः उत्तरम् इति स्वयं कल्पयित्वा लेखनीयं भवति। अग्रे सगुणौ इति दलस्य अनलङ्कृती पुनः क्वापि इत्यस्य च खण्डनं विश्वनाथेन कृतम् अस्ति। तद् कथं खण्डनं कृतम् इति अग्रिमकक्षायां द्रक्ष्यामः। मधुरभाषा संस्कृतम् मृदुलभाषा संस्कृतम् मृदुलमधुरमनोहरामृततुल्यभाषा संस्कृतम्